श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 24 सर्गः। अथ प्रस्थाप्य स हरीन् सुग्रीवो दक्षिणां दिशम् अब्रवीन्मेघसङ्काशम् सुषेणं नाम वानरम्। तारायाः पितरं राजा श्वशुरं भीमविक्रमम् अब्रवीत् प्राञ्जलिर्वाक्यम् अभिगम्य प्रणम्य च। महर्षिपुत्रं मारीचम् अर्चिष्मन्तं महाकपिं वृतं कपिवरैः शूरैः महेन्द्रसदृशद्युतिम् बुद्धिविक्रमसम्पन्नं वैनतेयसमद्युतिम् मरीचिपुत्रान् मारीचान् अर्चिर्माल्यान् महाबलान् ऋषिपुत्रांश्च तान् सर्वान् प्रतीचीमादिशद्दिशम्। द्वाभ्यां शतसहस्राभ्यां कपीनां कपिसत्तमाः सुषेणप्रमुखा यूयं वैदेहीं परिमार्गथा। सौराष्ट्रान् सह बाह्लीकान् चन्द्रचित्रांस्तथैव च स्फीतान् जनपदान् रम्यान् विपुलानि पुराणि च। पुम्नागगहनं कुक्षिं बकुलोद्दालकाकुलं तथा केतकखण्डांश्च मार्गध्वं हरिपुङ्गवाः। प्रत्यक्स्रोतोवहाश्चैव नद्यः शीतजलाः शिवाः तापसानामरण्यानि कान्तारगिरयश्च ये। तत्र स्थलीर्मरुप्रायाः अत्युच्छशिशिराः शिलाः गिरिजालावृतां दुर्गां मार्गित्वा पश्चिमां दिशम्। ततः पश्चिममागम्य समुद्रं द्रष्टुमर्हथा तिमिनक्राकुलजलं गत्वा द्रक्ष्यथ वानराः। ततः केतकखण्डेषु तमालगहनेषु च कपयो विहरिष्यन्ति नारिकेळवनेषु च। तत्र सीताञ्च मार्गध्वं निलयं रावणस्य च वेलातलनिविष्टेषु पर्वतेषु वनेषु च मुरचीपत्तनं चैव रम्यं चैव जटापुरम्। अवन्तीमङ्गलेपाञ्च तथा चालक्षितं वनं राष्ट्राणि च विशालानि पत्तनानि ततस्ततः। सिन्धुसागरयोश्चैव सङ्गमे तत्र पर्वतः महान् सोमगिरिर्नाम शतशृङ्गो महाद्रुमः। तत्र प्रस्थेषु रम्येषु सिंहाः पक्षगमाः स्थिताः तिमिमत्स्यगजांश्चैव नीडान्यारोपयन्ति ते। तानि नीडानि सिंहानां गिरिशृङ्गगताश्च ये दृप्तास्तृप्ताश्च मातङ्गाः तोयदस्वननिस्वनाः विचरन्ति विशालेऽस्मिन् तोयपूर्णे समन्ततः।
तत्र शृङ्गं दिवस्पर्शं काञ्चनं चित्रपादपं सर्वमाशु विचेतव्यं कपिभिः कामरूपिभिः। कोटिं तत्र समुद्रे तु काञ्चनीं शतयोजनां दुर्धर्षां पारियात्रस्य गत्वा द्रक्ष्यथ वानराः। कोट्यस्तत्र 24 गन्धर्वाणां तपस्विनां वसन्त्यग्निनिकाशानां घोराणां कामरूपिणाम्। पावकार्चिप्रतीकाशाः समवेताः समन्ततः नात्यासादयितव्यास्ते वानरैर्भीमविक्रमैः। नादेयञ्च फलं तस्मात् देशात् किञ्चित् प्लवङ्गमैः दुरासदाहिते वीराः सत्त्ववन्तो महाबलाः फलमूलानि ते तत्र रक्षन्ते भीमविक्रमाः। तत्र यत्नश्च कर्तव्यः मार्गितव्या च जानकी न हि तेभ्यो भयं किञ्चित् कपित्वमनुवर्तताम्। तत्र वैदूर्यवर्णाभः वज्रसंस्थानसंस्थितः नानाद्रुमलताकीर्णः वज्रो नाम महागिरिः। श्रीमान् समुदितस्तत्र योजनानां 100 समम् गुहास्तत्र विचेतव्याः प्रयत्नेन प्लवङ्गमाः। चतुर्भागे समुद्रस्य चक्रवान्नाम पर्वतः तत्र चक्रं सहस्रारं निर्मितं विश्वकर्मणा। तत्र 5 जनं हत्वा हयग्रीवं च दानवम् आजहार ततश्चक्रं शङ्खं च पुरुषोत्तमः। तत्र सानुषुरं येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः। योजनानि 64 वराहो नाम पर्वतः सुवर्णशृङ्गः सुमहान् अगाधे वरुणालये। तत्र प्राग्ज्योतिषं नाम जातरूपमयं पुरम् तस्मिन् वसति दुष्टात्मा नरको नाम दानवः। तत्र सानुषुरं येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः। तमतिक्रम्य शैलेन्द्रं काञ्चनान्तरनिर्दरं पर्वतः सर्वसौवर्णः धाराप्रस्रवणायुतः। तं गजाश्च वराहाश्च सिंहा व्याघ्राश्च सर्वतः अभिगर्जन्ति सततं तेन शब्देन दर्पिताः। यस्मिन् हरिहयः श्रीमान् महेन्द्रः पाकशासनः अभिषिक्तः सुरैराजा मेघो नाम स पर्वतः। तमतिक्रम्य शैलेन्द्रं
महेन्द्रपरिपालितं षष्टिं गिरिसहस्राणि काञ्चनानि गमिष्यथा तरुणादित्यवर्णानि भ्राजमानानि सर्वतः जातरूपमयैर्वृक्षैः शोभितानि सुपुष्पितैः तेषां मध्ये स्थितो राजा मेरुरुत्तमपर्वतः आदित्येन प्रसन्नेन शैलो दत्तवरः पुरा तेनैव मुक्तः शैलेन्द्रः सर्व एव त्वदाश्रयाः मत्प्रसादात् भविष्यन्ति दिवा रात्रौ च काञ्चनाः त्वयि ये चापि वत्स्यन्ति देवगन्धर्वदानवाः ते भविष्यन्ति रक्ताश्च प्रभया काञ्चनप्रभाः विश्वे देवाश्च वसवः मरुतश्च दिवौकसः आगत्य पश्चिमां सन्ध्यां मेरुमुत्तमपर्वतम् आदित्यमुपतिष्ठन्ति तैश्च सूर्योऽभिपूजितः अदृश्यः सर्वभूतानाम् अस्तं गच्छति पर्वतम् योजनानां सहस्राणि दशतानि दिवाकरः मुहूर्तार्धेन तं शीघ्रम् अभियाति शिलोच्चयम् शृङ्गे तस्य महद्दिव्यं भवनं सूर्यसन्निभं प्रासादगणसम्बाधं विहितं विश्वकर्मणा शोभितं तरुभिश्चित्रैः नानापक्षिसमाकुलैः निकेतं पाशहस्तस्य वरुणस्य महात्मनः अन्तरामेरुमस्तञ्च ताळो दशशिरा महान् जातरूपमयः श्रीमान् भ्राजते चित्रवेदिकः तेषु सर्वेषु दुर्गेषु सरस्सु च सरित्सु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः यत्र तिष्ठति धर्मज्ञः तपसा स्वेन भावितः मेरुसावर्णिरित्येव ख्यातो वै ब्रह्मणा समः प्रष्टव्यो मेरुसावर्णिः महर्षिः सूर्यसन्निभः प्रणम्य शिरसा भूमौ प्रवृत्तिं मैथिलीं प्रति एतावज्जीवलोकस्य भास्करो रजनीक्षये कृत्वा वितिमिरं सर्वम् अस्तं गच्छति पर्वतम् एतावद्वानरैः शक्यं गन्तुं वानरपुङ्गवाः अभास्करममर्यादं न जानीमः ततः परम् अवगम्य तु वैदेहीं निलयं रावणस्य च अस्तं पर्वतमासाद्य पूर्णे मासे निवर्तत ऊर्ध्वं मासान्नवस्तव्यं वसन् वध्यो भवेन्मम सहैव शूरो युष्माभिः
श्वशुरो मे गमिष्यति। श्रोतव्यं सर्वमेतस्य भवद्भिर्दिष्टकारिभिः गुरुरेष महाबाहुः श्वशुरो मे महाबलः। भवन्तश्चापि विक्रान्ताः प्रमाणं सर्व एव हि प्रमाणमेनं संस्थाप्य पश्यध्वं पश्चिमां दिशम्। दृष्टायान्तु नरेन्द्रस्य पत्न्याममिततेजसः कृतकृत्या भविष्यामः कृतस्य प्रतिकर्मणा। अतोऽन्यदपि यत्कार्यं कार्यस्यास्य हितं भवेत् सम्प्रधार्य भवद्भिश्च देशकालार्थसंहितम्। ततः सुषेण प्रमुखाः प्लवङ्गमाः सुग्रीववाक्यं निपुणं निशम्य आमन्त्र्य सर्वे प्लवगाधिपन्ते जग्मुर्दिशं तां वरुणाभिगुप्ताम्। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 24 सर्गः।